पृथिव्यां त्रीणि रत्नानि जल्मनं सुभाषितं मूढे पाषाणखण्डेषु रत्नसंज्ञा विधीयते अयं नीच परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधेव कुटुम्बकम् नमन्ति फलिनो वृक्षा नमन्ति गुणिनो जना शुष्कवृक्षाश्च मूर्खाश्च न नमन्ति कदाचन उद्यमः साहसं धैर्यं बुद्धि शक्ति पराक्रमः षडेते यत्र वर्तन्ते तत्र देव सहायकृत उद्यमेन हि सिद्धन्ति कार्याणि न मनोरथे नहि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगा दृष्टिपूतं न्यसेत् पादं वस्त्रपूतं पिबेत् जलम् शास्त्रपूतां वदेत् वाणीं मनःपूतं समाचरत्